नमो नमः। त्रिपाठी मनीषोऽहं। नवविधकालमानमध्ये अद्य वयं सर्वे चांद्र सौर श्रावण पितृ दिव्य गौरव और ब्रह्ममानमध्ये जानामि। तर्हि किं नवविधकालमानं? ब्राह्मं दिव्यं तथा पैत्रं प्रजापत्यं च गौरवं सौरं च सावनं चांद्र अर्चमानानि वै नमः। तो किं नाम चांद्रमानं? तो चंद्र संबंधी नाम चांद्रमानम् इति। चंद्र संबंधी मानं चांद्रमानम् इति। एतद् सूर्यचंद्र मशोर गत्यन्तरस्य 12 अंशांशमितं सिद्ध्यति। समीचीनं। सूर्यचंद्रमशोर गत्यन्तरस्य 12 सिद्ध्यति। यतोहि दर्शः सूर्येन्दुसंगमः इति दर्शपरिभाषाया रवीन्द्रोर्युति शनियुतिर्यावदन्या विधोर्मासः इति। चान्द्रमासपरिभाषया च सूर्यचन्द्रयोर्योगः दर्शान्ते भवति। सूर्येण सह योगान्तरं शशि तीव्रगत्या सूर्यादग्ने गच्छन् यदा प्रथमदर्शान्तबिन्दुः प्राप्नोति तदा तस्यैकभगडः रविरपि तद्बिन्दुतो स्वगत्याग्रतो भवति। अतो यदा चन्द्रः पुनश्च सूर्येण सह मिलति तदा द्वितीयदशान्तर। समीचीनम्। अत्र दशान्तरद्वयमध्यकालगतः चन्द्रमासः 30 तिथ्यात्मको भवति। दशान्तरद्वयमध्यकालगतः चान्द्रमासः 30 तिथ्यात्मको भवति। एका तिथिरेव चान्द्रदिनमिति। मासस्य 30 सस्तु चन्द्रहास्तिथिसंज्ञकः इति सार्वभौमे मुनीश्वरः। शिरोमणौ तो कालेन येनैति पुनः शशीनं क्रामन्भचक्रं किवरेण गत्यौ मासश्च चान्द्रो अङ्कयमा कुरामा पूर्णेष्वस्त्वकुदिन प्रमाण। तो इत्यस्मिन् प्रकारेण वयं सर्वे चान्द्रमानं ज्ञास्यामि या ज्ञास्यति। सौरमानं किं नाम सौरमानं? तो सूर्यसम्बन्धिमानं सौरमानं। तो रवेश्चक्रभोगो अर्कवर्षं प्रतिष्ठं संक्रान्त्याः सौर उच्यते। रवेश्चक्रभोगो अर्कवर्षं प्रतिष्ठं संक्रान्त्याः सौर उच्यते इत्यादि परिभाषया सूर्यः यावत् कालेन क्रान्तिवृत्ते मेषादितो मीनान्तं गच्छति तदेव सौरवर्षम् इति। वर्षे 12 मासाश्चक्रे 12 राशयश्च भवन्ति। 12 मासाश्चक्रे 12 राशयश्च भवन्ति। अतः राशिभोगकालः सौरमासो अंशभोगकालश्च सौरदिवस सिद्ध्यति। आधुनिकदृष्ट्या भूचक्रभ्रमणकाल सौरवर्षम् इति। तस्य सौरवर्षस्य मानम् अनुदिनं क्षयत्वं गच्छति। सावनमानं किं नाम सावनमानं? तो इनोदयद्वयान्तरं तदर्कसावनं दिनं तदेव मेदिनी दिनम् इति। भास्करोक्तसावनदिनपरिभाषया उदयाद् उदयं भानो सावनं तत्प्रकृतितम्। उदयाद् उदयं भानो सावनं तत्प्रकृतितम् इति। सूर्यसिद्धान्तोक्तपरिभाषया च कस्यापि ग्रहस्यैकम् उदयात् परमुदयं यावत् कालः तस्य सावनदिनसंज्ञकम् इति। अत्र सूर्यस्य एकस्माद् उदयात् परमुदयं यावत् काल एव सावनदिनसंज्ञया व्यवहारे च अस्माभिः प्रयुज्यते। अस्य अपरनाम भूदिनं कुदिनं मेदिनीदिनम् अपि भवति। एतत्तु मध्यस्फुटभेदेन द्विविधं। तत्र षष्ठीघटिकाः योग्यः रविगति कलास्तुल्याशवः स्कल्टु मध्यसावनदिन तथा च षष्ठीघटी प्लस रविगति कलोत्पन्नाशवः स्कल्टु स्फुटसावन। परंतु वर्षे मध्यम स्पष्ट सावनयोः संख्या समा एव भवन्ति, समान होती है। एकस्मिन् सौरवर्षे 365 दिन
15 अंश 30 कला 22 विकला और 30 प्रतिविकला होती है। श्रावण दिवसादयो भवन्ति यथा भास्कर गोलाध्याये पंचांगरामास्तिथयः खरामा पंचांगरामास्तिथयः खरामा शार्धद्विदस्रा कुदिनाद्यब्दे अस्यार्कमाशो अर्कलवः प्रतिष्ठं 30 दिन श्रावण मास एव। समीचीनमेव। तो श्रावण मास या श्रावणमानं वयं सर्वे जानीमः। अग्रे तु पितृमान किं नाम पितृमानं तो विधोर्मास एतच्च पैत्रं दुरात्रं समीचीनमिति परिभाषया चान्द्रमासात्मकं पितॄणाम् अहोरात्रं भवति। चान्द्रमासात्मकं पितॄणाम् अहोरात्रं भवति यतो हि पुराणोक्तया पितॄणां निवासस्थानं चन्द्रगोलपृष्ठोपरि भवति। पितॄणां निवासस्थानं चन्द्रगोलपृष्ठोपरि भवति अतएव ते दर्शान्तकालिक सूर्यं स्वखमध्ये पश्यति तेन तदा तेषां मध्याह्न कृष्णे पक्षे पक्षदले दिवसारम्भः शुक्ले पक्षदले रात्र्यारम्भः पूर्णिमान्ते च मध्यरात्रि सिद्ध्यति। यथोक्तं 30 तिथिभिर्मासै चन्द्रपितृमहं स्मृतं निशाचमासपक्षान्दौ तयोर्मध्ये विभागतः। अग्रे दिव्यमानं तो किं नाम दिव्यमानं तो देवसम्बन्धिमानं दिव्यमानम् अस्य परं नाम देवं नामपि विद्यते। सूर्यस्य 12 राशिभोः कालः सौरावदो भवति सैव देवशूराणाम् अहोरात्रसंज्ञकम् इति। यथोक्तं भास्करेण शिरोमणौ रवेश्चक्रभोगो अर्कवर्षं प्रतिष्ठं द्विरात्रं च देवाशूराणां तदेव। समीचीनं। परं त्वत्र देवाशूराणाम् अहोरात्रं सहैव नापि तु परस्परं व्यत्येन सिद्ध्यति। यद् देवानां दिनं सा दैत्यानां रात्रि यदसुराणां दिनं सा देवानां रात्रि इति। शास्त्रे देवासुराणां स्थितिक्रमेण सौम्ययाम्य ध्रुवस्थाने उत्तर और दक्षिण ध्रुवस्थाने कल्पिता अस्ति। येन आकाशगते ध्रुवे तयोः मध्ये भवतः अत्र ध्रुवाख्येन तेषां खमध्येन कृतं क्षितिजवृत्तं नाड्यवृत्तानुरूपमेव। अतो अत्र विषुववृत्तात् सौम्यदिशि मेषादि षड्राशि भ्रमन्तं सूर्यः देवा स्वक्षितिज ऊर्ध्वगतत्वेन पश्यन्ति येन दिनं दिनेशस्य यत्तो अत्र दर्शने इति दिनपरिभाषया षड्मासात्मकं तेषां दिनं क्षितिजाद् अधोगतत्वाद् दैत्यानां रात्रिरिति। याम्यगोले तुलादिषड्राशिषु सूर्यभ्रमणवशात् दानवास्तवमर्क स्वक्षितिजोर्ध्व पश्यन्ति येन तदा तेषां दिनं देवानां रात्रि इति। अत्र 30 सौरवर्षात्मकं दिव्यमासं सौरवर्षात्मकं दिव्यवर्षम् इति। समीचीनं। किं नाम गौरवः गौरवमानं। हमसे इस बार साक्षात्कार में गौरवमान के विषय में पूछा गया था कि 9 विध कालमान में गौरवमान क्या है। तो आइए जानते हैं गौरवमान। गौरवमान अस्य अपरं नाम गुरुर्मानं जैवमानं बार्हस्पत्यमानं विद्यते। मध्यगत्या भवोगेन गुरोर्गौरौ वत्सराः मध्यगत्या भवोगेन गुरौ गौरौ वत्सराः इति वसिष्ठवचनात् बृहस्पतेर्मध्यमराशिभोगात् संवत्सरं सांहितिका वदन्ति। बृहस्पतेर्मध्यमराशिभोगात् संवत्सरं सांहितिका वदन्ति इति भास्कर परिभाषया च मध्यमया पंचकलामितगत्याः बृहस्पतेराशिभोगकालः गौरवर्षसंज्ञको भवति। गुरोः राशिप्रवेशकाले एव द्वितीयसंवत्सरस्य प्रवेशकालो भवति। परन्तु संकल्पादिषु अस्य व्यवहारः चैत्रशुक्लादितो भवति। तत्र पंचकलामितमेकेन दिनेन तदा राशिमितं केन तो गुरु मध्यमगत्या राशिं गच्छति। अत्रापि तदा तस्य वर्षे एक राशि संचारो भवेत् तदा शुद्ध संवत्सरः
यदैकस्मिन्नेव वर्षे द्विराशिचारं कृत्वा वक्रगतिपूर्वकं पुनः पूर्वराशिं न प्राप्नोति तदा लुप्तसंवत्सरो भवति। अथ च द्विराशिचारपूर्वकं पुनः पूर्वराशिं मायाति तदातिचारं स्याद् अयं लुप्तसंवत्सरं स्थानविशेषे शुभकार्येषु नैष्ठः। अग्रे एवं अंतिम अष्टम प्रजापत्यमानं मनवंतरव्यवस्था च प्रजापत्यम् उदाहृतं न तत्र दुनिशोर्भेद। प्रजापति के मान में दिन और रात्रि का भेद नहीं होता है। मनवंतर व्यवस्था एवं प्रजापत्यमानं कथितं तो युगानां सप्ततिशैका मनवंतरमिह उच्यते। इति परिभाषया एक सप्ततिः महायुगैः मनुर्भवति एकतुल्यमेव प्रजापत्यमानं स्यादिति। अस्मिन् देवादिमानवं दिनरात्रयो विभागतः नास्ति। कल्पे 14 मनवः भवन्ति येषु वर्तमानकल्पे स्वयंभू स्वरोचिषे उत्तमजः तामसः रैवत चाक्षुषैजति षड्मनवः व्यतीता सम्प्रति सप्तमो वैवस्वत नाम मनुः प्रचलति। अग्रे एवं अंतिम ब्राह्ममानं नवविधकालमानमध्ये ब्राह्ममानं तो सहस्र संख्या महायुगैः कल्पः सिद्ध्यति। सहस्र संख्या महायुगैः कल्पः सिद्ध्यति। शैव कल्पः ब्राह्मणो दिनमेकं तावदेव प्रमाणिका तस्य रात्रिरपि अतो कल्पद्वयात्मकं ब्राह्मणोः रात्रमिति स्याद्। युगानां सहस्रं दिनं वेदशः सोऽपि कल्पो द्विरात्रं तु कल्पद्वयम्। एषः कल्पस्तु सौरवर्षं तद्द्वयं द्विनिशं धातु पूर्वोक्त परिभाषया शतवर्षस्मृतं कायुर्महाकल्पाभिधं तथा। सम्प्रति वर्तमाने श्रीश्वेतवाराहकल्पे ब्रह्मा आयुषो अर्धः गतः। परार्धे च 14 मनुषु षड्मनवः अग्रिमस्य मनोः 27 युगानि अग्रिममहायुगस्य च कृतत्रेता द्वापरयुगानि गतानि। कलियुगं च प्रचलति यस्मिंश्च कल्पादितः 3179 वर्षाणि तदन्तरचाभीष्टशकवर्षाणि गतानि। ब्रह्मादि शोपपत्तिषु अस्मिन्नेव ग्रन्थे अहोरात्रव्यवस्था प्रबन्धे लिखिता अस्ति। एतेषु सर्वेषु मानेषु स्वाहोरात्रसंख्या 30 मासः 12 च वर्षं भवति। कालमानानां किमुपयोगः? यद्यपि एतेषां सर्वेषामेव मानानां दृष्टादृष्टफलसिद्ध्यर्थम् उपयोगो भवति परन्तु येषु सौरचान्द्रनक्षत्रसामनैस्तु मानवानां व्यवहारो नित्यशः दृश्यते। सूर्यसिद्धान्ते चतुर्भिर्व्यवहारो अत्र सौरचान्द्रार्चसामनैः बारहस्पत्येन षष्ट्यब्दं ज्ञेयं नान्यैस्तु नित्यशः। या नित्यः अत्र चतुर्भिर्मानैः मानवानां व्यवहारदर्शनात् ज्ञेयं विनिमश्चतु मनुष्यमानम् इति भास्करेण शिरोमणौ प्रोक्तम् इति प्रसंगे अस्मिन् दिनरात्र्योर्मान संक्रांति अयन विश्व ऋतु वर्षयुगादीनां सौरमानेन मासातिथ्यस्य चन्द्रमानेन दिनमासवर्षाणां ज्ञानं ग्रहाणां मध्यमा ग्रहगति व्रतोपवास चिकित्सा सूतिकादिषु दिवसनिर्धारणं सामनमानेन घटिकादिकं च नक्षत्रमानेन सिद्ध्यन्ति। पुनः एकवारम् अत्र चतुर्भिर्मानैः मानवानां व्यवहारदर्शनात् ज्ञेयं विमिश्रं तु मनुष्यमानम्। शिरोमणौ भास्करेण प्रसंगेऽस्मिन् दिनरात्रयोर्मानं संक्रांतिः अयन विषुव ऋतु वर्षयुगादीनां च सौरमानेन मासतिथेय चान्द्रमानेन दिनमासवर्षेषाणां ज्ञानं ग्रहाणां मध्यमा ग्रहगति व्रतोपवास चिकित्सासूतिकादि दिवसस्य निर्धारणं श्रावणमानेन घटिकादिकाश्च नक्षत्रमानेन सिद्ध्यन्ति। वर्षानयन्तुर्यगपूर्वकम् अत्र सौरान् मासस्तथा च तिथयस्तुहीनांशुमानात् यत् कृच्छ्रसूतकचिकित्सवासराद्यं तत्सामनाञ्च घटिकादिकम् अर्चमानात्।
एवं भारतीयज्योतिषशास्त्रे सुव्यवस्थितरूपेण वैज्ञानिककालव्यवस्थाया च प्रतिपादिता अस्ति। अस्मिन् त्रुट्यादितो प्रलयान्तकल्पान्तकालगणना दृश्यते। अन्यत्र कुत्रापि एतादृशं सूक्ष्मं प्रतीचिनं प्राचीनतमं कालज्ञानं नोपलभ्यते। अतः कृतज्ञता वयं स्वपूर्वजानां ये तैरतादृशं ज्ञानं प्रदत्ताम् इति। इत्यस्मिन् प्रकारेण नवविधकालमानं वयं सर्वे जानीमः। समीचीनं। नमो नमः।